अथ पञ्चाशः सर्गः विशालान् कोशलान् रम्यान् यात्वा लक्ष्मणपूर्वजः अयोध्यामुन्मुखो धीमान् प्राञ्जलिर्वाक्यमब्रवीत् आपृच्छे त्वाम् पुरिश्रेष्ठे काकुत्स्थपरिपालिते दैवतानि च यानि त्वाम् पालयन्त्या वसन्ति च निवृत्तवनवासस्त्वा मनिर्णो जगतीपतेः पुनर्द्रक्ष्यामि मात्रा च पित्रा च सह सङ्गतः ततो रुचिरतां राक्षो भुजमुद्यम्य दक्षिणम् अश्रुपूर्णमुखो दीनो ब्रवीज्जानपदम् जनम् अनुक्रोशोदया चैव यथार्हम् मैव कृतः चिरम् दुःखस्य पापीयो गम्यतामर्थसिद्धये तेऽभिवाद्य महात्मान कृत्वा चापि प्रदक्षिणम् विलपन्तो नरा घोरम् व्यतिष्ठंश्च क्वचित् क्वचित् तथा विलपताम् तेषा मतृप्तानाम् च राघव अचक्षुर्विषयम् प्रायाद् यथार्कः क्षणदा मुखे ततो धान्यधनोपेतान् दानशीलजनांशिवान् अकुतश्चिद्भयान् रम्यांश्चैत्ययोपसमावृतान् उद्यानाम्रवणोपेतान् सम्पन्नशलिलाशयान् तुष्टपुष्टजनाकीर्णान् गोकुलाकुलसेवितान् रक्षणीयान् नरेन्द्राणाम् ब्रह्मघोषाभिनादितान् रथेन पुरुषव्याघ्रः कोशलानत्यवर्तत मध्येन मुदितम् स्फीतम् रम्योद्यानसमाकुलम् राज्यम् भोज्यम् नरेन्द्राणाम् ययौ धृतिमताम्बरः तत्र त्रिपथगाम् दिव्याम् शीततोयामशैवलाम् ददर्श राघवो गङ्गाम् रम्याम् ऋषिनिषेविताम् आश्रमैरविदूरस्थैः श्रीमद्भिः समलङ्कृताम् कालेऽप्सरोभिर्हृष्टाभिः सेविताम्भो हृदाम् शिवाम् देवदानवगन्धर्वैः किन्नरैरुपशोभिताम् नागगन्धर्वपत्नीभिः सेविताम् सततम् शिवाम् देवाक्रीडशताकीर्णाम् देवोद्यानयुताम् नदीम् देवार्थमाकाशगताम् विख्याताम् देवपद्मिनीम् जलाघाताट्टहासोग्राम् फेननिर्मलहासिनीम् क्वचिद्वेणीकृतजलाम् क्वचिदावर्तशोभिताम् क्वचित्स्तिमितगम्भीराम् क्वचिद्वेगसमाकुलाम् क्वचिद्गम्भीरनिर्घोषाम् क्वचिद्भैरवनिस्वनाम् देवसङ्घाप्लुतजलाम् निर्मलोत्पलसङ्कुलाम् क्वचिदाभोगपुलिनाम् क्वचिन्निर्मलबालुकाम् हंससारससङ्घुष्टाम् चक्रवाकोपशोभिताम् सदा मत्तैश्च विहगै रभिपन्नामनिन्दिताम् क्वचित्तीररुहैर्वृक्षैर्मालाभिरिव शोभिताम् क्वचित् फुल्लोत्पलच्छन्नाम् क्वचित् पद्मवनाकुलाम् क्वचित् कुमुदखण्डैश्च कुड्मलैरुपशोभिताम् नानापुष्परजोध्वस्ताम् समदामिव च क्वचित् व्यपेतमलसङ्घाताम् मणिनिर्मलदर्शनाम् दिशागजैर्बनगजैर्मत्तैश्च बनवा भरवारणैः
देवराजोपवाह्यैश्च सन्नादितवनान्तराम् प्रमदामिव यत्नेन भूषिताम् भूषणोत्तमैः फलपुष्पैः किसलयैर्भृताम् गुल्मैर्द्विजैस्तथा विष्णुपादच्युताम् दिव्यामपापाम् पापनाशिनीम् शंशुमारैश्च नक्रैश्च भुजङ्गैश्च समन्विताम् शङ्करस्य जटाजूटाद्भ्रष्टाम् सागरतेजसा समुद्रमहिषीम् गङ्गाम् सारसक्रौञ्चनादिताम् आससादमहाबाहुः शृङ्गवेरपुरम् प्रति तामूर्मिकलिलावर्ता मन्ववेक्ष्य महारथः सुमन्त्रमब्रवीत्सूत मिहैवाद्य वसामहे अविदूरादयम् नद्या बहुपुष्पप्रवालवान् सुमहानिङ्गुदीवृक्षो वसामोऽत्रैव सारथे प्रेक्षामि सरिताम् श्रेष्ठाम् सम्मान्यसलिलाम् शिवाम् देवमानवगन्धर्व मृगपन्नगपक्षिणाम् लक्ष्मणश्च सुमन्त्रश्च बाढमित्येव राघवम् उक्त्वा तमिङ्गुदीवृक्षम् तदोपययतुर्हयैः रामोऽभियायतम् रम्यम् वृक्षमिक्ष्वाकुनन्दनः रथादवतरत्तस्मा सभार्यः सह लक्ष्मणः रामोऽभियायतम् रम्यम् वृक्षमिक्ष्वाकुनन्दनः रथावदवतरत्तस्मात् सभार्यः सह लक्ष्मणः सुमन्त्रोऽप्यवतीर्याथ मोचयित्वा हयोत्तमान् वृक्षमूलगतम् राम मुपतस्थे कृताञ्जलिः तत्र राजा गुहो नाम रामस्यात्मसमः सखा निषादजात्यो बलवान् स्थपतिश्चेति विश्रुतः स श्रुत्वा पुरुषव्याघ्रम् रामम् विषयमागतम् वृद्धैः परिवृतो मात्यैर्ज्ञातिभिश्चाप्युपागतः ततो निषादाधिपतिम् दृष्ट्वा दूरादुपस्थितम् सह सौमित्रिणा रामः समागच्छद्गुहेन सह तमार्तः सम्परिष्वज्य गुहो राघवमब्रवीत् यथायोध्या तथेदम् ते राम किम् करवाणि ते ईदृशम् हि महाबाहो कः प्राप्स्यतथितिम् प्रियम् ईदृशम् हि महाबाहो कः प्राप्स्यत्यतिथिम् प्रियम् ततो गुणवदन्नाद्य मुपादाय पृथग्विधम् अर्घ्यम् चोपायनच्छीघ्रम् वाक्यम् चेदमुवाच स्वागतम् ते महाबाहो तवेयमखिला मही वयम् प्रेष्या भवान् भर्ता साधुराज्यम् प्रसादिनः भक्ष्यम् भोज्यम् च पेयम् च लेह्यम् चैतदुपस्थितम् शयनानि च मुख्यानि बाजिनाम् खादनम् च ते गुहमेवम् ब्रुवाणम् तु राघवः प्रत्युवाचः अर्चिताश्चैव हृष्टाश्च भवता सर्वदा वयम् पद्भ्यामभिगमाच्चैव स्नेहसन्दर्शनेन च भुजाभ्याम् साधुवृत्ताभ्याम् पीडयन् वाक्यमब्रवीत् दिष्ट्या त्वाम् गुह पश्यामि ह्यरोगम् सह बान्धवैः अपि ते कुशलम् राष्ट्रे मित्रेषु च वनेषु च
यत्विदं भवता किञ्चित् प्रीत्या समुपकल्पितं सर्वं तदनुजानामि नहि वर्ते प्रतिग्रहे कुशचीराजिनधरं फलमूलाशनं च मां विद्धि प्रणीतं धर्मे तापसं वनगोचरम् अश्वानां खादनेनाह मर्थी नान्येन केनचित् एतावतात्र भवता भविष्यामि सुपूजितः एते हि दयिताराज्ञः पितुर्दशरथस्य मे एतैः सुविहितैरश्वैर्भविष्याम्यहमर्चितः अश्वानां प्रतिपानञ्च खादनं चैव सोऽन्वशात् गुहस्तत्रैव पुरुषांस्त्वरितं दीयतामिति ततश्चीरोत्तरासङ्गः सन्ध्यामन्वास्य पश्चिमां जलमेवाददे भोज्यं लक्ष्मणेनाहृतं स्वयम् तस्य भूमौ शयानस्य पादौ प्रक्षाल्य लक्ष्मणः सभार्यस्य ततोऽभ्येत्य तस्थौ वृक्षमुपाश्रितः गुहोऽपि सह सूतेन सौमित्रिमनुभाषयन् अन्वजाग्रत्ततो राम मप्रमत्तो धनुर्धरः तथा शयानस्य ततो यशस्विनो मनश्विनो दाशरथेर्महात्मनः अदृष्टदुःखस्य सुखोचितस्य सा तदा व्यतीता सुचिरेण शर्वरी इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे पञ्चाशः सर्गः